Om Namo Bhagavate Sri Ramanaya. This is the Austin Satsang Samarpanam on the Bhagavan's Jayanti program. So we will start with the kids will go with few shlokas, and then we will end with Uma Sahasram. Om Shri Gurubhyo Namaha. Harihi Om. Gururbrahma Gururvishnu Gururdevo Maheshwaraha. Guru Sakshat Param Brahma Tasmai Shri Gurave Namaha. Gurave Sarvalokanam Vishaje Bhavarogina Nidhaye Sarva Vidyanam Dakshinamurtaye Namaha. Shruti Smriti Purananam Alayam Karunalayam Namami Bhagavatpada Shankaram Lokashankaram Apara Karuna Sindhum Jnanadam Shantarupinam Shri Chandrasekhara Gurum Pranamami Mudanvaham. Apara Satchit Sukhavari Rashehe Yasyormimatram Bhuvanam Samastam Guhahitam Tam Ramanam Gabhiram Chintavihinam Hridi Chintayami. So the younger kids will start with Guru Paduka Stotram. Ananta samsara samudyatala naukaryitabhyam guru bhaktitabhyam vairagya samrajyata pujanabhyam namo namah shri guru padukabhyam kavitvavarashidishakarabhyam daubhagyadabhyam buddhamadikabhyam दूरीकृतानं विपत्ततेभ्यां नमो नमः श्री गुरुपादुकाभ्यां गताययो श्रीपतितां समीयुः कदाचिदाप्याशुधजन्तवर्याः मूकाश्च पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्यां धार्मिकनिकाशपदाहिताभ्यां विमोहारिनिवारिकाभ्यां नमज्जनाभीष्टतरेप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां बालमौलिव्रजरत्नकान्ति सरिद्विराजज्जशकन्यकाभ्यां नृपत्वताभ्यां नृतलोकपन्तेः नमो नमः श्री गुरुपादुकाभ्यां पानकालाकपरम्पराभ्यां तापत्रयाहिर्दखमेश्वराभ्यां यार्याभिसंशोषणवाडवाभ्यां नमो नमः श्री गुरुपादुकाभ्यां समाधिसर्गप्रदैवताभ्यां समाधिदानव्रतदीक्षिताभ्यां समाधमाधृस्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां स्वाचाभराणाम् अखिलेश्वराभ्यां स्वाहा सहायाक्षदुरन्दराभ्यां पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कामादिसर्पव्रजलारूढाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां नृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमः श्री गुरुपादुकाभ्यां Sadgurunath Maharaj Ki Jai. So we will continue with Aditya Hridayam being the beginning of Uttarayana. Start. ततो युद्धः परिश्रान्तं समरे चिन्तयार्पितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैश्य समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं
पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवः सुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवत्साध्या ह्यश्विनो मरुतो मनुः वायुर्वह्निः प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्या खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिरश्वसहस्राक्षिः तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो मास्करो रविः अग्निगर्भोऽतितेः पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेदी ऋग्यजुस्सामपार्गः घनवृष्टिरपां मित्रो विन्ध्यवीथिः प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसाम् अपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्यायादित्यवक्षसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीगराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिं ये तत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागत्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवद्ददा धारयामास सुप्रीतो राघवः प्रयतात्मान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराशं यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अतरविरवदन्निरीक्ष्य रामं मुदितमनाः प्रहृष्यमानः दिशि चरपति संशयं विदित्वा सुरगणमध्ये गतो वचस्वरेति. So we will continue with Meenakshi Pancharam. Start. उद्यद्भानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्ठीं स्फुटदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवानानिधिम् मुक्ताहारलसत्किरीटरुचिरां
पूर्णेन्दुवक्रप्रभाम् चिन्नूपुरकिङ्किणीमणिधराम् पद्मप्रभाभासुराम् सर्वाभीष्टफलप्रदाम् गिरिसुताम् वाणीरमासेविताम् मीनाक्षीम् प्रणतोऽस्मि सन्ततमहम् कारुण्यवारानिधिम् श्रीविद्याम् शिववामभागनिलयाम् श्रीकारमन्त्रोज्ज्वलाम् श्रीचक्राङ्कितबिन्दुमध्यवसतिम् श्रीमत्सभानायकीम् श्रीमत्षण्मुखविघ्नराजजननीम् श्रीमज्जगन्मोहिनीम् मीनाक्षीम् प्रणतोऽस्मि सन्ततमहम् कारुण्यवारान्निधिम् तरनायकीं भयहरां ज्ञानप्रदां निर्मलां श्यामां कमलासनाश्रितपदां नारायणस्यानुजां वीणावेणुवाद्यरसिकां नानाविधानम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् नानायोगि मुनीन्द्र निवसतिम् नानासिद्धिप्रदाम् नाना पुष्पविराजिताम् श्रीबलाम् नारायणेनार्चिताम् नाद ब्रह्ममयीम् पराजितराम् नानाक्षरत्वात्मिकाम् मीनाक्षीम् प्रणतोऽस्मि सन्ततमहम् कारुण्यवारानिधिम् Mata Maharajni ki jai. So we will follow this with Ambashtaka. चेटी भवन्निखिल खेटी कदम्ब तरुवाटी शुनाकी पटली कोटीरचारुतर कोटी मणि किरण कोटी करम्बित पदा पाटीरगन्ध कुचशाटी कवित्व परिपाटी मगाधिपसुता घोटी कुलादधिकधाटी मुदार मुखवीटी रसेन तनुताम् कूलातिगामि भयतूलावलिज्वलन कीला निजस्तुति विधा कोलाहलक्षपितकाला मरीकुशल कीलालपोषण नभाः स्थूला कुचे जलद नीला कचे कलितलीला कदम्ब विपिने शूलायुध प्रणतिशीला विभातु हृदि शैलाधिराजतनया यत्राशयोल्लगति तत्रा गजा वसतु कुत्रापि निस्तुलशुका तुत्रामकालमुखसत्राशण प्रकरसूत्रानकारि चरणा चत्रा नीलातिरयपत्राभिराम गुणस्मित्रा मरीसमवधूः कुत्रा सहन्मणि विचित्रा कृतस्फुरितपुत्रादिदान निपुणा त्वयि पायण प्रभृति शापायुधत्रिदिवसोपानधूलिचरणा पापापहस्वमनुजापानुलीन जनता पापनोद निपुणा नीपालया सुरभिधूपालका दुरितकूपादुदञ्चयतु माम् रूपाभिका शिखरि भूपाल वंशमणिदीपायिता भगवती यालीभिरात्मतनुताली सकृत्प्रियकपाली सुखेलति भय व्यालीनकुल्यसितचूली भराचरणधूली लसन्मुनिवरा बाली भृतिश्रवसिताली दलं वहति याली कशोभितिलका ताली करोतु मम काली मनस्वपदनाली कसेवनविधौ न्यङ्काकरे वपुषि कङ्कादिरक्तपुषि कङ्कादिपक्षिविषये त्वं कामनामयसि किं कारणं हृदयपङ्कारि मे हि गिरिजाम् शङ्काशिलानिशितटङ्कानमानपदशङ्कानमानसुमनो झङ्कारिमानततिमङ्कानुपेत शशिशङ्काशिवक्त्रकमलाम् कुम्भावती समविडम्बा गणेन नवतुम्बावि सविधा शम्बाहुलेय शशिबिम्बाधिराम मुखसम्बाधितस्तनभरा
अम्बाकुरङ्गमदजम्बालरोचिरिहलम्बालकादिशतु मे बिम्बाधरा विनतशम्बायुधादिनकुरम्बा कदम्ब विपिने इन्धानकीरमणिबन्धा भवे हृदयबन्धावती वरसिका सन्धावती भुवन सन्धारणेऽप्यमृतसिन्धावुदारनिलया गन्धानुभानुमुहुरन्दालवीतकशबन्धा समर्पयतु मे शम्धामभानमुपुरन्धानमाशुपदसन्धानमप्यगसुता माता महाराज्ञी की जय। We will do Shambhudanardam, okay, in a slower pace. चित निकुञ्चित पदं छल छलं छलितमञ्जुकटकम् पतञ्जलि दृगञ्जनमनञ्जनमचञ्चल पदं जनन भञ्जनकरम् कदम्बरुचिमम्बरवसं परममम्बुदकदम्बकविडम्बकगणम् चिदम्बुधिमणिम्बुध हृदम्बुजरविं परचिदम्बरनटं हृदि भज परं त्रिपुरभञ्जनमनन्तकृतकङ्कणमखण्डरयमन्तरहितम् विरिञ्चिसुरसंहति पुरन्दर विचिन्तितपदं तरुणचन्द्रमकुटम् परं पदविखण्डितयमं भसितमण्डिततनुं मदनवञ्चन परम् चिरन्तनममुं प्रणवसञ्चितनिधिं परचिदम्बरनटं हृदि भज अबन्तमखिलं जगदभङ्गगुणतुङ्गममतं धृतविदुं सुरसरिते रङ्गनि कुरुम्बधृतिलं पटजटं शमनरं वरहरं भवहरम् शिवं दशदिगन्तरविजृम्भितकरं कररसं मृगशिशुं पशुपतिम् हरं शशिधनञ्जय पतङ्गनयनं परचिदम्बरनटं हृदि भज अनन्तनवरत्नविलसत्कटककिङ्किणिचलं छल छलं छलरवम् मुकुन्दविधिहस्तगतमद्दडलयध्वनिधिमितनर्तनपदम् शकुन्तलधवल्लिरधनं द्विमुखशृङ्गिरिटिपिङ्गिगणसङ्गनिकटम् दनन्दनकप्रमुखवन्दितपदं परचिदम्बरनटं हृदि भज अनन्तमहसं सृजशवन्द्यचरणं मुनिहृदं तव सन्तममलम् कबन्धवियदिन्ववनिगन्धवहवह्निमखबन्धुरविमञ्जुवपुषम् अनन्तविभवं त्रिजगदन्तरमणिं त्रिनयनं त्रिपुरखण्डनपरम् तनन्दमुनिवन्दितपदं सकरुणं परचिदम्बरनटं हृदि भज अचिन्त्यमलिवृन्दरुचिबन्धुरगलं पुरितकुन्दनिकुटुम्बधवळम् मुकुन्दसुरवृन्दबलहं त्रिकृतवन्दनलसन्तमहिकुण्डलधरम् अकम्पमनुकम्पितरतिं सुजनमङ्गलनिधिं गजहरं पशुपतिम् धनञ्जयनुतं प्रणतरञ्जनपरं परचिदम्बरनटं हृदि भज परं सुरवरं पुरहरं पशुपतिं जनितदङ्किमुखषण्मुखममुम् दृढं कणकपिङ्गलजटं तनकपङ्कजरविं सुमनसं हिमरुचिम् असङ्ख्यमनसं जलधिजन्मकरलं कवलयन्तमतुलं गुणनिधिम् सनन्दवरदं शमितमिन्दुवदनं परचिदम्बरनटं हृदि भज
अजं क्षितिरथं भुजगपुङ्गवगुणं कनकशृङ्गिधनुषं करलसते पुरङ्गपृदुटङ्कपरशुं रुचिरकुङ्कुमरुचिं दमरुकं च दधतम् मुकुन्द विशिखं नमदवन्द्यफलदं दिगमवृन्दतुरगं निरुपमम् सचण्डिकममुं झटिति संहति पुरं परचिदम्बरनटं हृदि भज अनङ्गपरिपन्थिनमजं क्षितिधुरन्धरमलं करुणयन्तमखिलम् ज्वलन्तमनलं दधतमन्तकरिपुं सततमिन्द्रमुखवन्दितपदम् उदञ्चदरविन्द्रकुलबन्धुशतबिम्बरुचितं हतिसुगन्धिवपुषम् पतञ्जलिनुदं प्रणवपञ्जरशुकं परचिदम्बरनटं हृदि भज इति स्तवममुं भुजगपुङ्गवकृतं प्रतिदिनं पठति यः पितमुखः ततः प्रभुपदप्रियदर्शनपदं सुललितं चरणशृङ्गिरहितम् ततः प्रभवसम्भव हरिप्रमुखदिव्यनुत शङ्करपदम् स गच्छति परं न तु जनुर्जलनिधिं परमदुःखजनकं दुरितदम् Namaः Parvati-pateye. We will do Langata. ब्रह्मपुरादिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं तामदहं करुणाकरलिङ्गं सदा शिवलिङ्गं सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरलिङ्गं प्रणमामि सदा शिवलिङ्गं कर्णगणामरिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं सर्वशत्रुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावे भक्तिप्रियेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरपूजितलिङ्गं सुरगणपुष्पसदार्चितलिङ्गं परागणं लिङ्गं तत्प्रणमामि सदा शिवलिङ्गं त्रियाश्रममिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सहोदरे Dudaya Shivani Potri. We'll continue with Lakshmi Narasimha Karavalapaswami. श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिराजित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिबोध लक्ष्मी नृसिंह मम देहि करावलम्बम्
ब्रह्मेन्द्र रुद्र मरुदर्क किरीटकोटि संघट्टिताङ्घ्रि कमलामलकान्तिकान्त लक्ष्मी लसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारदावदहनाकरभीकरोरु ज्वालाबलीभिरतिदग्धतनोरुहस्य त्वत्पादपद्मसरसीं शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थबडिशाग्रजशोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारकूपमतिघोरमगाधमूलम् सम्प्राप्य दुःखशतसर्वकुलस्य दीनस्य देव कृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारभीकरकरीन्द्रकराभिघात निष्पीड्यमान वपुषस्तकलार्थिनाश प्राणप्रयाण भवभीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसार सर्प विषदिग्ध महोग्रतीव्र दंष्ट्राग्रकोटि परिदष्ट विनष्ट मूर्तेः नागादिवाहन सुदोग्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम् संसार वृक्षमकबीजमनन्त कर्म शाखायुतं कर्णपत्रमनङ्गपुष्पम् आरुह्य दुःखफलिनं चकितं दयाळो लक्ष्मी नृसिंह मम देहि करावलम्बम् संसार सागर विशाल कराळकाल नक्यग्रह ग्रसित निग्रह विग्रहस्य व्यग्रस्य राग निचयोन्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसार सागर निमज्जन मुह्यमानम् दीनं विलोकय विभो करुणानिधे माम् प्रह्लादकेन परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम् संसार घोर गहने चरतो मुरारे मारोग्रभीकर मृग प्रचुरादितस्य आतस्य मत्सर निदाघ सुदुःखितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् बद्ध्वा गळे यमभटा बहुतर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतं माम् एकाकिनं परवशं चकितं दयाळो लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञ मधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम् येकेन चक्रमपरेण करेण शङ्ख मन्येन सिन्धुतनयामबलं व्यतिष्ठन् वामेतरेण वरदा भयपद्मचिह्नम् लक्ष्मी नृसिंह मम देहि करावलम्बम् अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् प्रह्लाद नारद पराशर पुण्डरीक व्यासादि भागवत पुण्डव श्रीनिवास भक्तानुरुक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण ये तत् पठन्ति मनुजा हरिभक्तियुक्ताः तेयं सरोजमखाण्डरूपम्
गोपिका जीवनस्मरणं गोविन्द गोविन्द. The kids will conclude with Dashavatara Stuti. नामस्मरणादन्योपायं न हि पश्यामो भवतरणे. राम हरे कृष्ण हरे तव नाम वदामि सदा नृहरे. वेदोद्धार विचारमते सोमकथानव संहरणे. मीनाकार शरीर नमो भक्तं ते परिपालय मां. हरिभक्तं ते परिपालय मां. मन्थानाचलधारण हेतो देवासुर परिपाल विभो. कूर्माकार शरीर नमो भक्तं ते परिपालय मां. हरिभक्तं ते परिपालय मां. भूचोरकहर पुण्यमते क्रीडोद्धृत भूदेव हरे. क्रोडाकार शरीर नमो भक्तं ते परिपालय मां. हरिभक्तं ते परिपालय मां. हिरण्यकशिपुच्छेदन हेतो प्रह्लादाभयधारण हेतो नरसिंहाच्युत रूप नमो भक्तं ते परिपालय मां. हरिभक्तं ते परिपालय मां. भवबन्धन हर विततमते पादोतक विरतागदते. वटुपटु वेशमनोज्ञ नमो भक्तं ते परिपालय मां. हरिभक्तं ते परिपालय मां. क्षितिपति वंश क्षयकर मूर्ते क्षितिपति कर्ता हर मूर्ते. भृगुकुल राम परेश नमो भक्तं ते परिपालय मां. हरिभक्तं ते परिपालय मां. सीतावल्लभ दाशरथे दशरथ नन्दन लोकगुरो. रावणमर्दन राम नमो भक्तं ते परिपालय मां. हरिभक्तं ते परिपालय मां. कृष्णानन्द कृपा जलधे कंसारे कमलेश हरे. कालियमर्दन लोकगुरो भक्तं ते परिपालय मां. हरिभक्तं ते परिपालय मां. दानवसतिमानापहर त्रिपुर विजय मर्दन रूप. बुद्धज्ञाय च बौद्ध नमो भक्तं ते परिपालय मां. हरिभक्तं ते परिपालय मां. शिष्टजनावन दुष्टहर खगतुर गौतम वाहन ते. कल्कि रूप परिपाल नमो भक्तं ते परिपालय मां. हरिभक्तं ते परिपालय मां. नामस्मरणादन्योपायं न हि पश्यामो भवतरणे. राम हरे कृष्ण हरे तव नाम वदामि सदा नृहरे. गोपिका जीवनस्मरणं गोविन्द गोविन्द. Go back, the adults can come. So we will continue for the rest of 20 minutes with Uma Sahasram. So last online satsang, we finished at the 25th Stabakam. So we will start with the 26th one, which is the Apita Pujamba Stabakam. Come in, Brett. श्री उमाय नमः. हर नमः पार्वतीपतये. हर आगम विन्मति कैरविणीनां बोधमजस्रमसौ विदधानः. पातु महेशवधूवदनांशो आसशची सकलानि कुलानि. आयतलोचन चुम्बितकर्णा
दानयशोजिततो यदकर्णा शोणनगेशमनः प्रियवर्णा नाशयता जगदातिमपर्णा वेदतुरङ्गविलोचन भाग्यम् वेदशिरो निचयैरपि मृग्यम् शोकविदारिसुधाकिरणास्यम् शोणगिरौ समलोकिरहस्यम् पुञ्च समस्तमनोरथलाभे संशयमध्यकरामलकाभे दृक्पथमापनगेन्द्रतनूजा सोऽहमितः परमन्तरराजा शिल्पविदः प्रतिमां प्रविशन्ति स्वल्पविदां तरणाय चकास्ति शोणधराभृति सम्प्रति लब्धा हन्तचिरादियमेव ममाम्बा भारतभूवलयेऽत्र विशाले तत्त्वनघानि बहूनि गृहाणि हास्य विगीतसुधाकरबिम्बा शोणगिरौ रमतेऽत्र मदम्बा वारितसंश्रितपातकजाला वारिधिवीचिनिरङ्कुशलीला वारिजपत्रविडम्बननेत्रा मुखेन सपुत्रा आयतवक्रघनासितकेशी तोययवमनरिपो हृदयेशी काशसुमाच्छयशाः परमेशा पाशभिधस्तु तवेन्दुविभूषा पङ्कजसम्भव पूजितपादा पङ्कविनाशन पावननाम किङ्करकल्पलतापरमेयम् शङ्करनेत्रसुधाशरणं नः चञ्चलदृग्विनतामरवल्ली पञ्चपृषत्कशरासनझिल्ली काञ्चनगर्भमुखप्रणुतेयम् पञ्चमुखप्रमदशरणं नः अम्बविधूय भटान्मदनादि नूपुरनादभिभीषिकयैषः हन्तजहारबलेन मनो मे शोणनगाङ्घ्रिनिवासिनि तेङ्घ्रिः कर्णपुटे कुरु मुग्धममोक्तिम् मुञ्चधनादिषु मानसशक्तिम् शोणगिरीन्द्रवधूपदभक्तिम् शीलय शीलय यास्यसि मुक्तिम् जीर्णतरे जरयाखिल देहे बुद्धिबलं च विलुम्पति मोहे अन्तसवित्रितपन्मतिरन्ते सेवितुमिच्छति नाचरणं ते तन्त्रविदो नभयोनितु चक्रम् शोणधराधररूपमुशन्ति अर्धममुष्य वपुर्मदनावेरर्धमहेन्द्रसुते तव गात्रम् अस्तु नगेश्वर नन्दिनि लिङ्गम् तैजसमेतदिहापि तवांशः पीतगुणस्य विना तव योगम् देवि शिवस्य कुतः खलु तेजः स्थापितमूर्तिरियं तव नाम्या पूजयितुं जगदीश्वरि रम्या शोणनगार्धमिदं तव रूपम् कीर्तयितुं न गजेधुतपापम् शोणनगार्धतनो निशमङ्के धारयसेयि गुहं रमणाख्यम् आगतमप्ययिहामुगुरम्बो चाटयसे गणपं ननु कस्मात् अङ्कजुषे रमणाय नुदातुम् मानववेषधराय गुहाय शोणनगार्धनतो बहुदुग्धम् मातरपीतकुचेह विभासि
पूर्णसमाधिवशात् स्वपिषित्वम् पीतमपीतकुचेम्बन वेत्सि अङ्गजुषारमणेन सुतेन प्रेक्षपतेष्टमुरोरुहदुग्धम् ज्ञानसाह्वयमम्बरिपीय संयमसौ मुनिराट्ते ज्ञानमयो भवदीश्वरि सर्वः पुष्यति येन तनुं हि तदात्मा प्रीतिपदाय पयोधर कुम्भा पार्वती धीमय दुग्धमपीतात् अस्तु गुहाय शिवे बहुदत्तम् किञ्चिदिवेश्वरि धारय मह्यम् प्रौढमिमं यदि वेत्सि तनूजम् शैलसुते मदवारिदधानम् मास्तु पयोवितरानघमन्नम् येन दधानि महेश्वरि शक्तिम् स्वार्जितमेव मया यदि भोज्यम् सम्मद एव ममाखिलमातः आशिषमग्र्यणमामयि दत्त्वा प्रेषययानि जयानि धरित्रीम् विद्युति वीक्ष्य विलासा वीक्षित कर्मणि लक्ष्य रहस्य पार्वणचन्द्रमुखी ललिताङ्गी तैजसलिङ्ग सखी शरणन्नः मातरपीतकुचेरुणशैलाधीश्वर भामिनि भामहनीये साधु विधाय समर्पयते ते दोदकमाल्यमिदं गणनाथः। श्री उमाये नमः। नमः पार्वतीपतये हर हर भोले। 27 विधुन्वन्द्वान्तानि प्रतिदिशमधर्मं परिहरन् श्रियं व्यादन्वानः सपदिशमयन् दुःखपटलम् सहस्राणां भोजेन्द्रमसदृशं मे प्रजनयन् प्रचण्डायाश्चण्डास्थितहसितलेशो विजयते अधीनां शीर्षेषु ज्वलितगवकीलीन्द्रसदृशम् विनम्राणां शीर्षेष्वमृतकरबिम्बेन लुलितम् विरोधिर्द्वान्तानां तरुणतरणिप्राभवकरम् प्रचण्डायाश्चण्ड्याश्चरणमसतां हन्तु विभवम् भजे भासां शालां निखिलधिषणानां जनिभुवम् बलानां माधात्रीं निखिलभुवनेन्द्रस्य दयिताम् भजन्ते राङ्गीतैर्मधुसमयमाद्यप्यतवधूकलापकृत्यैर्हयवदन पङ्केरुहदृशः ज्वलन्ति तेजोभिर्महिषमथने यातवतनुर्लसन्ति लावण्यैर्गिरिशरमणे यातवतनुः विना क्रोध प्रीति न किमपि तयोर्भेदकमभूत् तयोराज्ञा दुर्गा भवति ललितान्या विनुते सहस्रं भानूनां भवति दिवसानामधिपतेः सहस्रं शीर्षाणां भवति भुजगानामधिपतेः सहस्रं नेत्राणां भवति विबुधानामधिपतेः सहस्रं बाहूनां भवति समये हैमवतिते प्रसन्नो भक्तेन्दुर्न च नयनयोः कोऽप्यरुणिमा न कम्पो बिम्बोष्ठे स्मितमपि लसत्काशविशदम् सरोजाधः पाणिः किरविरजितः कोमलतमोज्ज्वलच्छूलं द्वासी जननि तव शुम्भाय भयतम्
वधे शुम्भस्यासीतनजननिया काचन तनुर्ददानाद्याशतकी शशिकिरणसारोपमरुचिः इमां ध्यायं स्मरहरसखिव्याकुलमिदम् मनो मे विश्रान्तिं भजति भजतां कल्पलतिके यदि त्वं संहारे पटुरसि सवित्रिजगतस्तदेतत्त्वां याचे तरसि गृहगर्भादिविनुते इमे मे पाप्मानो भगवति नदन्तो बहुविधास्तदेषु प्रख्यातम् प्रतिभयतमं दर्शय बलम् बिभेदोरः क्रोधा कनककशिपोरब्धितनया कुचग्रावोद्विधिधैरतिशितशिखैः किल नखैः त्वया दत्तां श्रक्त्यर्धहरिशरीराय जगता विनेत्रे पुंसेऽस्मै जननिरणरङ्गस्तवरमे अजेयस्त्रैलोक्य प्रकटित पताकः फलभुजाम् विरौजां यत्कारागृहपरिचयी पंक्तिवदनः सहस्रारं साक्षात् शरीरं तमजयत् तदैवावेशेन प्रियपरशुरं द्विजशिशुः त्वदीया सा शक्तिः सकलजगत्तेऽप्यनलसा पुराकलं यस्यान्ते तनयमयि हित्वा नृपरिपुम् अभिक्षत्काकुत्स्थं दशमुखकुलोन्माथविधये सहस्रांशुं हित्वा शशिनमिव घस्रे गलति भाम् कृते लोकव्राते भगवति भवत्यैव स पुरा हरिः कीर्तिं लब्धुं चतुरमतिरायाति समये त्वया लोकत्राणे जननि रचिते राक्षसवधात् यशो वाप्तुं विष्णुर्मिलति च कुतो एष निपुणः स्वरूपं ते वज्रं वियति रजसां सूक्ष्ममहसा उपाधिस्ते स्तोमो भवति च ललाटापितनुभा अरुद्धा ते व्याप्तिर्बलमतिदत्तं बलनिधेः सहस्रांशस्वस्य प्रभवति समस्तस्य च शिवे यतः कालव्याजात् प्रजसि भुवनं वैद्युतमहः प्रभावात् कालीं त्वामयि विदुरतः पण्डितवराः प्रभो शस्त्रं भूत्वा रमसि यदवीं वज्रवपुषा प्रचण्डां चण्डीं तद्भगवति भनन्त्यक्षयबले मयि त्वामेवेन्द्रं कथयति मुनिः कश्चिदजरे त्वया शस्त्राढ्यं तं भजति तु परस्तत्त्वविदुषीः युवा माता पुत्रो भगवति विभाज्यौ अभवत् ततो हीनां द्वेधा विबुधजनगोष्ठीषु गतयः विदुर्वाणा विश्वं विविधगुणभेदैः परिणमत् विधुन्वाना भावान् भुवनगतिरोधाय भवतः वितन्वाना सर्वं चलवदचलं काचिदवितुं विचिन्वाना जन्तो कृतलवमभीषा विजयते प्रभाभानोऽन्यद्भवसि सकलस्याखिलपणि प्रचण्डा शक्तिः सत्यखिल भुवनेशस्य तपतः सुधांशोद्योत्नेव प्रमदयसि चेतः प्रविशतो भवन्ती भूतादेर्दहरकुहरं मोदलहरी प्रचण्डा गौरी वा त्वमसि वसुरुद्रार्कविकुले भीमः शम्भुर्वा विभुरभयतः पादसुहृदाम्
तयोरेकं रूपं तव सह विभोः केलति महत्यमुष्मिन्नाकाशे धवलमहसि क्रीडति परम् विभक्ता याद्वेधा त्वमसि गगने शीतमहसस्तथा रम्ये बिम्बे ज्वलितललितस्त्रीतनुविधा तयोर्ब्रूहि शाने जननि कतमा मे जनमभूः पुरा जन्मन्यासीद् विकटमथ वैरुग्रीव सुषुवे दृशो भेदा दृष्टेर्न भवति भिदा कापि कलयोर्न भेदाद् भिन्नं स्यात् कृतमभिमानैक्यवशतः भिदातन्वोरेवं न भवति भिदायै तव शिवे वियद्देशे चण्ड्यां सितमहसि गौर्यां च भवति तवच्छिन्नं शीर्षं विदुरखिलधात्यागमविदो मनुष्याणां मस्ते बहुलतपसां यद्विदलिते सुषुम्नायां नाड्यां तनुकर्णसम्पर्करहिता बहिःशक्त्या युक्ता विगतचिरनिद्रा विलससि उताहो तन्वन्द्यां भृगुकुलविधात्र्यां पितृगिरा तनोजे दच्छिन्ने शिरसि भयलोलाक्षि नलिने यथास्तेजो भीमं निजमयि यथक्षुद्रमनघम् तदाहुस्त्वामम्ब प्रथितचरिते कृत्तशिरसम् हुतं धारा ज्वाला जटिलकरुले शस्त्रदहने तपस्विन्याः कायं भगवति यदाम्ब त्वमैषया तदा तस्याः कण्ठप्रगलदसृजः कृतशिरसः प्रबन्धेन प्राप्तो भुवनविनुतः कोऽपि महिमा निधे स्वत्तो हृत्वा भगवति न लज्जे भुवि सृजन् रसक्षोणीर्वाणी स्वरमलयशस्तौरभनुषः नृपोद्यानात् सूनोत्कलमपहरन् भक्तिनटनम् वितन्वानस्तस्मै मुहुरपहरन् सेवकैव दधाना सन्तोषं मनसि सुकवीनामतितरा प्रत्यग्रं विभुतसदसे भावमलघुम् कुलानामुत्साहं सपदि विदधानाश्रवधू पराणां शोभन्ता जगति शिखरिण्यो गणपतेः। श्री उमाये नमः। हर नमः पार्वतीपतये। अंतर्वलक्षपरिधिभ्रममादधानो वक्त्रस्य पूर्णदुहिनद्युतिमण्डलस्य हासः करोतु भवतां परमं प्रमोदं शुद्धान्तपङ्कजदृशः प्रमथेश्वरस्य सम्मोहनानि दुहिनां शुकलाधरस्य सञ्जीवनानि सरसीरुहसायकस्य सन्दीपनानि विनतेषु जनेषु शक्तेः संहर्षणानि मम सन्तु शिवास्मितानि पापानि मे हरतु काचन कृत्तशीर्षा मातापदाम्बुज भुजिष्य वितीर्ण हर्षा या भक्तलोकवरदान विधौ विनिद्रा वासं कमण्डलधुनी पुलिने करोति षष्ठावतार जननावनिरेकवीरा धीमाधुनोतु दुरितानि गणाधिपस्य या भक्तरक्षण विधावति जातरूका पुण्येकमण्डलधनी पुलिने च कास्ति क्षेनाय चेद्गतरजां निरातिदेश शिक्षेद चेद्बहुगुणस्तनयः सवित्रीं दाह्यं शरीरमखिल प्रभुरीश शक्तिः यद्याविवेश च कथा परमाद्भुतेयम् पुत्रः प्रियस्तव शिरः सहसा च कर्त
कृत्रा च हर्षभरिता भवति नर्त नो तस्य पापमपि नो तव कापि हानिः नाशोऽस्य हा भुजभुपामहवत्पिपाकः अम्बैव सा सुरभिरर्जुन भूपतिर्याम् वीर्याञ्जहार स च भार्गव आजहार तस्याह ते परगृहस्थितिरेव हेतुः गन्धर्वदर्शनकथा रिपुकल्पितैव छिन्नानि नोदति शरीरभृतां शिरांसि तत्पूज्यते जगदिरेणुकमेव शीर्षम् कृताः कलेबरवतां कठिनाभयो न चेतोऽधिनोति सुरभिर्मृगनाभिरेकः प्राणा वसन्ति शिरसा रहिते शरीरे लीला सरोजति शिरस्तु करेस्य कृत्तम् तन्निघ्नमेतदखिलं च धियैव धीराः पश्यन्तु नन्दनगरे तदिदं विचित्रम् प्राणेश्वरी विधिपुरे लसतः पुरारे अङ्गीकरोतु शरणागतिमम्बिका मे लब्धं निपीय यदुरोरुहकुण्ठलदुधम् अनन्तमूर्तिरभवत् कविचक्रवर्ती अप्राप्य लोकरचनावनपातनेषु यस्याश्रयोऽपि पुरुषः करुणाकटाक्षम् नैवेशते किमपि सा जगदेकमाता परा प्रकृतिरस्पघनाशिनीनः प्रबोध शशिनो हृदयोदयस्य नौकाभिपञ्चलिनिधौ पतताञ्जनानाम् एतध्वजस्य ललिता त्रिरुचिः पताका चिन्ममास्तु शरणं शिवमूलकीका मौलो महेन्द्र सुदृशः सुमनो निकाय संशोभिते सदसि मान्य इवाभिजातः रेणुश्च पञ्च प्राणाय सा भवतु भूतपतेर्वधूर्णः अम्बावृणोति परितोऽप्यमन्त्रकारो नाथमेव मम किं तु कुलं च देशम् शीघ्रं मदीय हृदयोदय पर्वताग्रे श्रीमारुदेतु तव पादमयूखमाली कष्टं दुनोतु मम पर्वतपुत्रिकाया प्रत्यग्रपङ्करुहबान्धवकान्तिकान्तम् अमोरुहासनमौलिरत्न ज्योतिर्विशेषितगुणं चरणारविन्दम् चिन्तयामि समरे गिरिशं जिगीषोः कामस्य हंसनिवहस्य निमन्त्रणानि शृण्वन्तु मे विपदमद्रिकुमारिकायाः पदमृदिन्द्रकटकत्वनितानि तानि यः सर्वलोकमथनं महिषं जिगाय यस्यैव कर्मदमनं च तदन्तकस्य नावीनराकृतिभूतो नभसस्तमङ्घ्रिम् मञ्जीरनादमधुरं शरणं व्रजामि आपन्महोग्रविषनाशिनिमग्नमेतम् दीनं त्वदीयचरणं शरणं प्रपन्नम् करुणा परिपूर्णचित्ते वित्तेशमित्रकुलनारितवैव भारः लोकाधिराज्ञिपतितं विपदन्धकूपे समृद्धदृष्टिमभितस्ति निरक्षणाभिः मातः समुद्धर कृपा कलिते मृडानि पुत्रं करेण जगतामभयङ्करेण अस्य त्वदीयपदपङ्कज किङ्करस्य दुर्भाग्यपाकविफलीकृतपौरुषस्य प्राणेश्वरी प्रमथलोकपतेरुपायम् वीक्षस्वतारणविधौ निपुणे त्वमेव मृत्युञ्जयोर्मणिपीठतटे निषण्णे ताटङ्गकान्तिबहुलीकृतगण्डशोभे माणिक्यकङ्कणलसत्करवारिजाते जाते कुलाचलपते दहिपातकन्नः किं ते वपुर्जननि
पाहारि नीलमणिमेक च कान्तुभागो बन्धूकपुष्पकलिका रुचिवा स्मरामि त्वं सुन्दरी नृपतिजातिजितस्त्वमम्बा उमावती त्वमजरे भुवनेश्वरी त्वम् काली त्वमीश्वरि शुकार्धकधारिणी त्वम् तारा त्वमाश्रितविपत्तनासिधारा त्वं भैरवी भगवती बगलामुखी त्वम् रामा च सा कमलकाननचारिणी त्वम् कैलासवासि नयनामृतभानुरेखे को वेदते जननि जन्मवतां विभूतिः धुन्वन्तु सर्वविपदः सुकृतप्रियाणाम् धुन्वन्तु चाखिल सुखान्यघलालसानाम् आवज्य भूरि करुणम् रुजित्तरुण्याश्चित्तं वसन्त तिलकाः कविभक्तुरेताः श्रीमाय नमः। हर नमः पार्वतीपतये। हर महादेव। यथोपमात्मा भवसि त्वमेव तथो न वाच्यं मम किञ्चिदस्ति यथा तवेष्टं गुरुभां तथैव त्वाम् आत्मनाथं रमणं भजामि। ओम नमो भगवते श्रीरमणाय। Thank you for the opportunity. We are handing it over back to you.